ओम श्रीगुरुभ्यो नमः। हरिः ओम्। प्राक्कक्षायां कालस्य भावनायाम् अन्वयः केन सम्बन्धेन भवति इत्येवं दृष्टमासीत्। तत्रापि नैसमभिव्याहारे नैसमभिव्याहाराभावे अनन्तरं यदि नश्यति जानाति इत्यादिकमस्ति चेत् नश्यति इत्यस्ति चेत् कथं तत्र अन्वयः इत्यादिकं दृष्टम्। एवं सम्बन्धः तत्र तत्र भिद्यते चेदपि कार्यकारणभावभेदः नास्ति इत्येवम् उक्तमस्ति। इदानीं तत्रैव विचारः सम्बन्धभेदेन अन्वये कार्यकारणभाव आनन्त्यशङ्कापरिहारो न चैवम् एकविशेष्यत्वलाभेऽपि सम्बन्धभेदेन समभिव्याहारज्ञानस्य कार्यकारणभाव आनन्त्यतादवस्थ्यम् इति वाच्यम्। यद्यपि एकः एव विशेष्यः इत्यंशस्तु लब्धः तत्र भावनायाः एव विशेष्यत्वं न त्वन्यस्य इत्येवं रूपेण एकस्यैव विशेष्यत्वम् इति लब्धं। तथापि सम्बन्धः भिन्नः भिन्नः वर्तते। अत्र कालस्य सामान्यतः पचति इत्यादौ नै कालिकसम्बन्धः आधेयत्वसम्बन्धः नै घटितस्थले पुनः यत्र प्रतियोगिनः प्रसिद्धिरस्ति तादृशस्थले स्ववृत्ति अभावप्रतियोगित्वं वर्तमानकालिक अभावप्रतियोगित्वम् इत्येवं सम्बन्धः अस्ति। नश्यति इत्यादिषु स्थलेषु स्ववृत्त्युत्पत्तिकनाशीयत्वसम्बन्धः अस्ति। इत्येवं सम्बन्धः भिद्यते। अतः समभिव्याहारज्ञानस्यापि भेदः वर्तते। समभिव्याहारज्ञानं नाम तत्र नश्यति धातुसमभिव्याहारे अन्यः सम्बन्धः, अनन्तरं नैघटितसमभिव्याहारे अन्यः सम्बन्धः, नै अघटितस्थले नश्यति धातुः यदि नास्ति चेत् अपरः सम्बन्धः इत्येवं समभिव्याहारज्ञानं भिन्नं भिन्नं भवति इति कृत्वा तादृशसमभिव्याहारज्ञानस्य कार्यकारणभाव आनन्त्यं स्यात्। समभिव्याहारज्ञानमपि कारणं भवति। समभिव्याहारज्ञानं भिद्यते इति कृत्वा कार्यकारणभावानन्त्यं स्यात् किल। अतः एक एव कार्यकारणभावः इति कथं वक्तुं शक्यते? कार्यकारणभावानन्त्यमस्ति एव किल इति शङ्का। अत्र उच्यते वस्तुतः सम्बन्धभेदेऽपि सम्बन्धसामान्येन तत्प्रकारकतद्विशेष्यकशाब्दबुद्धित्वावच्छिन्नं प्रति तादृशसमभिव्याहारज्ञानस्य कारणता इत्येवम् एकस्यैव तस्योपपत्तौ सम्बन्ध अननुगमस्य अदोषत्वात्। यद्यपि सम्बन्धभेदः अस्ति तथापि सम्बन्धसामान्येन विचारः क्रियते। सम्बन्धसामान्येन तत्प्रकारकतद्विशेष्यकशाब्दबुद्धित्वावच्छिन्नं प्रति तादृशसमभिव्याहारज्ञानस्य कारणता इत्येवम् एकः एव कार्यकारणभावः एकस्यैव तादृशकार्यकारणभावस्य उपपत्तिरस्ति इति कृत्वा सम्बन्ध अननुगमः अस्ति चेदपि दोषो नास्ति इत्येवम्। तत्प्रकारकतद्विशेष्यकशाब्दबुद्धित्वावच्छिन्नं प्रति कीदृशसमभिव्याहारज्ञानं कारणम् इत्येव तत्र विचारः क्रियते। अतः सम्बन्धसामान्यम् अङ्गीकृत्य अतः तादृशकार्यकारणभावः एकः एव पर्यवस्यते इति कृत्वा तत्र सम्बन्ध अननुगमः अस्ति चेदपि दोषो नास्ति इत्येवम्। तत्रैव समीचीनतया एकः दृष्टान्तः दर्श्यते। यथैव हि संयोगसमवायकालिकादिसम्बन्धभेदेऽपि घटवद्द्रव्यम् इत्येवंविधवाक्यात् सम्बन्धसामान्यसंसर्गके घटप्रकारके मत्वर्थद्रव्यविशेष्यके शाब्दबोधे जाते पश्चात् सम्बन्धस्य तत्त्वेन जिज्ञासायां प्रमाणान्तरेण तात्पर्ये अवधारिते यत्र एकस्मिन्नेव संसर्गे तात्पर्यम् अवधारितं तत्र तत्संसर्गे एव शाब्दबोधपर्यवसानम्। यथैव हि संयोगसमवायकालिकादिसम्बन्धभेदेऽपि घटवद्द्रव्यमित्येवं विधवाक्यात् घटवत् द्रव्यम् इत्येवं वाक्यप्रयोगः अस्ति। द्रव्यं घटवत् इत्येवं वाक्यप्रयोगः अस्ति। अत्र घटवत् इत्यनेन कः सम्बन्धः विवक्षितः इति तत्र पुनः विशेषतः विचारः भवति। तत्र संयोगसम्बन्धोऽपि वक्तुं शक्यते। यदि द्रव्यमित्यनेन भूतलं स्वीक्रियते घटवदित्यत्र संयोगसम्बन्धः स्वीकर्तुं शक्यते। यदि द्रव्यमित्यनेन कपालः स्वीक्रियते तर्हि तत्र घटवत् इत्यत्र समवायसम्बन्धः भवति। यदि तु द्रव्यमित्यनेन कालः स्वीक्रियते
तर्हि घटवत् इत्यनेन सम्बन्धः कालिकसम्बन्धः तत्र भवति इत्येवम्। अतः संयोगसम्बन्धोऽपि भवितुमर्हति, समवायसम्बन्धोऽपि भवितुमर्हति, कालिकसम्बन्धोऽपि भवितुमर्हति। इत्येवम् अनेके सम्बन्धाः आदिशब्देन दैशिकविशेषणतासम्बन्धः अपि स्वीकर्तुं शक्यते। तत्र दिनकर्यादिषु अत्रेदं बोध्यमित्यत्र भावानामपि दैशिकविशेषणतासम्बन्धः स्वीकृतः प्रतिबन्धकभावनिरूपणकाले। अतः तादृशदैशिकविशेषणता सम्बन्धः अपि भावानां प्रसिद्ध्यति इति दिनकर्यां यदुक्तं तदनुरोधेन आदिशब्देन सोऽपि स्वीकर्तुं शक्यते। इत्येवं रूपेण घटवद्द्रव्यमित्यनेन यः कश्चन सम्बन्धः संयोगो वा समवायो वा कालिको वा दैशिकविशेषणतासम्बन्धो वा भवितुमर्हति। तत्र यावत्पर्यन्तं द्रव्यमित्यनेन किं स्वीक्रियते इति स्पष्टतया न ज्ञायते, तावत्पर्यन्तं सम्बन्धः स्पष्टतया नैव अवगम्यते इत्येवमस्ति स्थितिः। इत्येवं तत्र एवं सम्बन्धसामान्यसंसर्गकः एव तत्र बोधो भवति प्रथमतः। घटप्रकारकः सम्बन्धसामान्यसंसर्गकः मत्वर्थद्रव्यविशेष्यकः शाब्दबोधो भविष्यति इत्येवं। तादृशशाब्दबोधः यदा भवति तदुत्तरकाले सम्बन्धस्य तत्त्वेन जिज्ञासायां सम्बन्धसामान्यं तत्र अवधारितम्। इदानीं सम्बन्धः विशेषतः जिज्ञास्यते। कः सः सम्बन्धविशेषः इति जिज्ञासायां प्रमाणान्तरेण तात्पर्ये अवधारिते। अन्येन केनचित् प्रमाणेन द्रव्यमिति इत्यनेन किं ग्राह्यम् इति यदि अवधारणं भवति, तर्हि तदुत्तरकाले यत्र एकस्मिन्नेव संसर्गे तात्पर्यम् अवधारितं, तात्पर्य अवधारणम् एव तत्र मुख्यमस्ति। तात्पर्यम् एकस्मिन्नेव संसर्गे यद्यवधारितं, तर्हि तत्र तत्संसर्गे एव शाब्दबोधपर्यवसानं भविष्यति। नाम द्रव्यम् इत्यनेन तत्र एतदेव विवक्षितं, भूतलमेव विवक्षितं इति यदि स्वीक्रियते, अथवा कालः एव विवक्षितः इति भवतु। तत्र कालः एव यदि विवक्षितः तर्हि कालिकसम्बन्धातिरिक्तसम्बन्धः तत्र वक्तुं न शक्यते। संयोगो वा समवायो वा दैशिकविशेषणता इत्यादिकं न भवति काले। अतः एकस्मिन्नेव संसर्गे कालिकसंसर्गे एव तात्पर्यं व्यवधार्यते, तर्हि तत्संसर्गे एव कालिकसंसर्गे एव शाब्दबोधः पर्यवस्यति। यदि तु अनेकेषु संसर्गेषु तात्पर्यमस्ति वक्तुः इत्यत्र भूतलम् इति स्वीक्रियतां, तर्हि भूतले संयोगेनापि भवति, कालिकेनापि घटः भवति। तस्मात् अनेकेषु सम्बन्धेषु यदि तात्पर्यमस्ति इत्यदि उच्यते, तत्र अनेकेषु शाब्दबोधपर्यवसानम् अपि वक्तुं शक्यते। अतः उभयसम्बन्धेन स्वीक्रियते। यथा तत्र अन्यस्मिन्नपि स्थले समवायकालिकसम्बन्धेन सत्तावत्वम् इत्येवं तत्र न्यायग्रन्थेषु लभ्यते। सत्तावत्वं केन सम्बन्धेन इति चेत् समवाय कालिक इत्येतदुभयसम्बन्धेन सत्तावत्वम् इत्येवं परिष्कारः कश्चन अस्ति। अतः उभयसम्बन्धेन सत्तावत्वम् इत्येवं तद्वदत्र अनेकेषु सम्बन्धेषु तात्पर्यं भवति वा इति चेत् भवति। तत्र स्थलविशेषे एवं स्वीकर्तुं शक्यते। अतः अनेके सम्बन्धाः तात्पर्यविषयीभूताः भवन्ति चेत् अनेकेष्वेव सम्बन्धेषु तत्र शाब्दबोधस्य पर्यवसानम् अङ्गीकर्तुं शक्यते। तत्र च वस्तुतः तात्पर्य अविषयीभूतस्यापि सम्बन्धस्य त्वेन बोधस्य प्रमाणान्तराधीनत्वात्, तात्पर्य अविषयीभूतः न तात्पर्यविषयीभूतस्यापि बोधस्य प्रमाणान्तरेण नाम तत्त्वेन यः बोधः प्रमाणान्तराधीनः अस्ति इति कृत्वा शाब्दबोधे च सम्बन्धत्वेनैव बोधात् न घटवद्द्रव्यम् इत्येवंविधसमभिव्याहारज्ञानस्य कार्यकरणभावानन्त्यम्। अतः तात्पर्यविषयीभूतः यः सम्बन्धः सः तत्त्वेन बोधः प्रमाणान्तराधीनः अस्ति। तादृशसम्बन्धस्य यः तत्त्वेन बोधः, तात्पर्यविषयीभूतोऽपि यः सम्बन्धः, तस्य च यः तत्त्वेन बोधः सः प्रमाणान्तराधीनः अस्ति इति कृत्वा, तर्हि शाब्दबोधे कथं भानं? सम्बन्धत्वेनैव बोधः अस्ति, तत्त्वेन बोधः नास्ति, यतोहि इदं प्रमाणान्तरेण गम्यमस्ति इत्येवम्। अतः घटवद्द्रव्यम् इत्येवंविधसमभिव्याहारज्ञानस्य कार्यकरणभावानन्त्यं यथा नास्ति, न भवति इति न इति पूर्वमस्ति। न घटवद्द्रव्यमित्येवंविधसमभिव्याहारज्ञानस्य कार्यकरणभावानन्त्यम्। अतः यत्र अनेकेषु पर्यवसानम् उच्यते चेदपि तत्र इदं नास्ति, किं नास्ति, कार्यकरणभावानन्त्यम् इत्यादि नोच्यते।
पर्यवसितबोधमादायैव बाधबुद्धिप्रतिबद्धप्रतिबन्धकभावः। यदि एवमुच्यते सम्बन्धविशेषः नैव अवगम्यते इत्यद्युच्यते, तर्हि घटवद्द्रव्यम् इति यदि ज्ञानमस्ति, द्रव्यं न घटवत् इति बुद्धिः प्रतिबध्यते। तत् कथं स्यात्? प्रतिबद्धप्रतिबन्धकभावार्थम् अत्र सम्बन्धविशेष अवधारणादिकमपेक्षते एव। तर्हि अस्य अत्र प्रतिबद्धप्रतिबन्धकभावः अवधारयितुं शक्यते। तत् कथम् इति चेत् सः प्रतिबद्धप्रतिबन्धकभावः पर्यवसितबोधमादायैव भवति। शुद्धं घटवद्द्रव्यम् इत्येवमुच्यते चेत् विशेषतः तत् प्रतिबद्धप्रतिबन्धकभाव इत्यादि न भवति। अतः पर्यवसितबोधमादायैव बाधबुद्धिप्रतिबद्धप्रतिबन्धकभावः भवति इत्येव। तत्रैव विशेषतः प्रदर्शनं क्रियते। अत एव संयोगेन न घटवद्द्रव्यम् इति बाधबुद्धिसत्त्वेऽपि। बाधबुद्धिः कीदृशी इति चेत् संयोगेन न घटवद्द्रव्यम् इति बाधबुद्धिः वर्तते चेदपि घटवद्द्रव्यम् इति बुद्धिर्जायमाना सम्बन्धान्तरमादाय पर्यवस्यति। इदानीं तत्र कपालः अत्र पुरतः अस्ति। कपालस्य उपरि घटः समवायेन वर्तते इत्येवमस्ति। संयोगेन तु नास्ति। यतः द्रव्यं न संयोगेन न घटवत् द्रव्यमित्यनेन कपालः विवक्षितः इत्येवं स्वीक्रियताम्। इत्येवं बाधबुद्धिरस्ति। पुनः घटवद्द्रव्यमित्युच्यते चेत् बुद्धिर्जायते एव। नाम तत्र बुद्धिर्जायते नाम तथा बोधः भवत्येव। घटवद्बुद्धिः घटवद्द्रव्यमित्यनेन बोधः कश्चन भवत्येव। यद्यपि बाधबुद्धिरस्ति तथापि बोधः भवत्येव। सः च बोधः यथा सम्बन्धान्तरमादाय पर्यवस्यति तद्वत् सम्बन्धान्तरमादाय पर्यवस्यति। संयोगविषये नाम तत्र तर्हि इदं बाधबुद्धिः वर्तते चेत् कथं सम्बन्धः इत्यादि चेत् तत्र उच्यते संयोगविषयता तु तस्याः आपाततः प्रतीता बाध्यते इति स्वानुभवसिद्धमेतत्। संयोगविषयता तु तस्याः नाम घटवद्द्रव्यम् इति बुद्धेः या संयोगविषयकता संयोगविषयकत्वं यद्वर्तते तत् आपाततः प्रतीता नाम घटवद्द्रव्यमित्यनेन संयोगोऽपि तत्र वक्तुं शक्यते इति भाति। अतः आपाततः प्रतीता या संयोगविषयकता नाम संयोगविषयत्वं तद् बाध्यते, तदंशः एव बाध्यते। समवायादिसंसर्गकत्वं बाध्यते इति तु नास्ति। समवायादिविषयकत्वं बाध्यते इति तु नास्ति। तदंशे प्रतिबद्धप्रतिबन्धकभावः वक्तुं न शक्यते इत्येवम्। अतः इति अयमंशः स्वानुभवसिद्धः इत्येवम्। घटो नास्ति इत्यादौ वा संयोगसमवायाद्यवच्छिन्नप्रतियोगितारूपसम्बन्धभेदः अनुसन्धेयः। स्थलान्तरं प्रदर्श्यते। स्थलान्तरे एवमेव अस्ति इति स्थलान्तरं प्रदर्श्यते। किमर्थम् इति चेत् तत्र घटवद्द्रव्यम् इति वाक्यं स्वीकृतमस्ति। तत्र वत् इत्यनेनैव सम्बन्धः कश्चन बुध्यते। अत्र संसर्गः अस्ति अभेदः। यतोहि घटवत् द्रव्यम् इति उभयमपि तत्र प्रथमान्ततया अस्ति। अतः घटवत् द्रव्यम् अस्ति इत्यादि अस्ति इति पदमध्याह्रियते चेदपि उत्तरकाले घटवत् एवञ्च द्रव्यम् अनयोः यः सम्बन्धः सः अभेदः पर्यवस्यति। वत् इत्यत्र सम्बन्धी कश्चन बुध्यते, मतुपः सम्बन्धी इत्याद्यर्थः सम्बन्धः इति वा। स च पदार्थविधया बुध्यते। घटवत् इत्यस्मिन् स्थले सम्बन्धः अथवा सम्बन्धी यत्किञ्चित् स्वीक्रियते सः पदार्थविधया बुध्यते। सम्बन्धी इत्येव वक्तव्यं। सम्बन्धी सः पदार्थविधया बुध्यते। सम्बन्धी इत्यनेन सम्बन्धवान् इति तत्र यः प्रविष्टः सम्बन्धः स च पदार्थविधयैव बुध्यते, न तु संसर्गविधया। यतः मतुबा बुध्यमानः सम्बन्धः पदार्थविधयैव भासते, न तु संसर्गविधया इति कृत्वा प्रकृतदृष्टान्तः अयं नोपपद्यते। इदानीं दार्ष्टान्तिकेन तौल्यं नास्ति। अत्र इदानीं किं वक्तव्यं कालस्य आख्यातार्थकृतौ यदा अन्वयः उच्यते तत्काले संसर्गः तत्त्वेन बुध्यते न वा इत्यादि विचारः क्रियमाणः अस्ति। तत्र दृष्टान्तः वक्तव्यः, संसर्गः तत्त्वेन न बुध्यते इत्येव। परन्तु किम् उक्तं घटवद्द्रव्यम् इति वाक्यमत्र निर्दिष्टम्। एतद् अनेन जायमाना बुद्धिः इति। तत्र तु सम्बन्धः पदार्थविधयैव भासते। उक्तस्थले कालः
कालस्य यः संसर्गः कालिकसम्बन्धावच्छिन्नवृत्तित्वम् इत्यादि सः एतद् संसर्गविधया भासते। अतः यत् सामान्यतः कार्यकारणभावः उक्तः तत्विशेषकशाब्दबुद्धित्वावच्छिन्नं प्रतीति तदपि अत्र न अन्तर्भवति। यतोहि अत्र सम्बन्धी प्रकारः अस्ति। अतः तदादायापि अयं दृष्टान्तः न घटते। अतः दृष्टान्तान्तरमुच्यते यत्र संसर्गः यत्र सम्बन्धः केनापि पदेन न बुद्धः तादृशस्थलमुच्यते। घटवद्द्रव्यमित्यत्र सम्बन्धः यः विवक्षितः सम्बन्धः अत्र अभेदरूपसम्बन्धः अप्यस्ति स च न प्रकृते विचारविषयः अस्ति। घटवत् इत्यत्र यः सम्बन्धः मतुप्रत्ययेन अवगम्यमानः सम्बन्धः तदादाय अत्र विचारः क्रियमाणः अस्ति। स तु पदार्थविधया भासते। प्रकृते दार्ष्टान्तिकेन सह तुल्यता नास्ति इति यदि विचार्यते अतः द्वितीयं स्थलमुक्तं घटो नास्ति इत्येवम् इत्यादौ। एवञ्च पर्वते वह्निः इति वा स्वीकर्तुं शक्यते आदिशब्देन। घटो नास्ति इत्यादौ वा संयोगसमवायाद्यवच्छिन्नप्रतियोगितारूपसम्बन्धभेदः अनुसन्धेयः। अत्र घटो नास्ति इत्यादिषु स्थलेषु नास्ति इत्यस्ति। अत्र अभावः तत्र प्रतीयते। घटत्वावच्छिन्नप्रतियोगिताः अभावः प्रतीयते। स च इदानीं कदाचित् संयोगेन घटो नास्ति समवायेन घटो नास्ति इत्यादि यत्किञ्चित् तत्र वक्तुं शक्यते। सामान्यतः घटो नास्ति इत्यत्र घटत्वावच्छिन्नप्रतियोगिताः अभावः। सम्बन्धः कः इत्येतदर्थम् अत्र न किञ्चित् पदमस्ति। अतः संयोगसमवायाद्यवच्छिन्न आदिशब्देन कालिकसम्बन्धो वा संयोगसमवायाद्यवच्छिन्नप्रतियोगितारूपसम्बन्धभेदः अस्ति चेदपि सः संसर्गविधयैव भासते इति वक्तव्यम्। अस्ति चेदपि तत्र यथा कार्यकारणभावानन्त्यं समभिव्याहारज्ञान अनन्त्यमित्यादि यथा नोच्यते तद्वदत्रापि तादृशकार्यकारणभावानन्त्यमित्यादि अपेक्षा नास्ति इत्येवम्। तत्र सामान्यतः नैयायिकरीत्या अत्र पदप्रयोगः कथं भवति इति चेत् घटो नास्ति इत्यस्मिन् स्थिते नास्ति न इत्यनेन अभावः बुध्यते। तस्मिन् अभावे घटः प्रतियोगितासंसर्गेण अन्वयते। घटप्रतियोगिकः अभावः इत्येवम्। तत्रैव पुनः घटत्वं धर्मिपारतन्त्र्येण प्रतियोगितायाम् अन्वेति अवच्छेदकता धर्मिपारतन्त्र्यम् अवच्छेदकत्वम् इत्येवं घटत्वावच्छिन्नप्रतियोगिता इति लभ्यते। तत्रैव संसर्गः अपि वक्तुस्तात्पर्यानुरोधेन प्रवेश्यते। यदि तात्पर्यं ज्ञातं सम्बन्धविषये उच्यमानः अस्ति इत्येव संयोगविषये अत्र निरूप्यमाणमस्ति इत्यादि ज्ञायते चेत् तर्हि तत्र विशेषतः संयोगसम्बन्धोऽपि प्रतीयते तात्पर्यानुरोधेन संसर्गविधया। अतः अयं दृष्टान्तः युज्यते प्रकृतसम्बन्धित्वे युज्यते। अतः तत्र यथा कार्यकारणभावानन्त्यमित्यादि नास्ति तद्वदत्रापि श्रमः नास्ति इत्यनुसन्धेयम् इत्येवम्। अतः सम्बन्धभेदेऽपि न कार्यकारणभावभेदः। एवं विशेष्यप्रकारभेदेऽपि तदनुगमकधर्मैक्ये न तदानन्त्यम्। संसर्गस्थले तु निरूपितम् अन्यस्मिन्नपि स्थले एवमेव अननुगमः नाम यत्र भिद्यते चेदपि प्रकारविशेष्यादिभेदः अस्ति चेदपि आनन्त्यं नास्ति इत्येवं तत्र निरूपणं क्रियते। तत्र यथा प्रकारविशेष्यादिभेदेऽपि इति प्रकारः स्थलविशेषे प्रकारः अन्यः विशेष्यः अन्यः भवति। परन्तु प्रकारस्य विशेष्यस्य च अनुगमकः धर्मः एकः लभ्यते। विशेष्यस्य अनुगमकः धर्मः एकः प्रकारस्य धर्मः एकः इति लभ्यते चेत् तत्रापि आनन्त्यं न भवति। कार्यकारणभावाद्यानन्त्यं नास्ति। तत्र उदाहरणम् उच्यते न हि श्वेतरक्तादिप्रकारभेदे घटपटादिरूपविशेष्यभेदे वा नामार्थयोः अभेदान्वयः इति व्युत्पत्तिर्भिद्यते। नामार्थयोरभेदेनैव अन्वयः इति काचन व्युत्पत्तिः। तस्याः व्युत्पत्तेः भेदः भवति इति तु नास्ति। सा व्युत्पत्तिः न भिद्यते।
यद्यपि नामार्थाः भिद्येरन् तत्र श्वेतः घटः, रक्तः घटः इत्यत्र प्रकारभेदः अस्ति, विशेष्यः एकः एव अस्ति। चेदपि नामार्थयोरभेदान्वयः इति न भिद्यते। अथवा श्वेतः घटः, श्वेतः पटः इत्यत्र विशेष्यभेदः अस्ति, घटपटादिरूपविशेष्यभेदः अस्ति, प्रकारः एकः एव अस्ति। चेदपि नामार्थयोरभेदान्वयः इति व्युत्पत्तेर्भेदः नाङ्गीक्रियते। किमर्थम्? अनुगमकः धर्मः अस्ति, विशेष्यस्य प्रकारस्य च अनुगमकः धर्मः नामार्थत्वमित्येवम्। तत् सर्वत्र तुल्यमस्ति इति कृत्वा विशिष्यप्रकारः अन्यः अन्यः अथवा विशेष्यः अन्यः अन्यः भवति चेदपि कार्यकारणभावानन्त्यं नोच्यते, तद्वदत्रापि आनन्त्यं नास्ति, आनन्त्यादिरूपः न आपादनीयः इत्येवम्। न चेति अत्र इदानीं ततः ऊर्ध्वं व्याख्यानं न च। अयमर्थः सर्वत्र भावनारूपविशेष्यस्य एकत्वेऽपि तत्र तत्र सम्बन्धानां विलक्षणत्वात् तत्तत्संसर्गकबोधे तत्तत्समभिव्याहारस्य कारणतानां कल्पनीयतया कार्यकारणभावानाम् आनन्त्यं दुष्परिहरम् इति अवतरणिका अत्र उच्यते। सर्वत्र भावनारूपविशेष्यस्य एकत्वेऽपि विशेष्यम् एकमेव अस्ति, भावना इति। तत्र सम्बन्धानां विलक्षणत्वात् सम्बन्धः भिद्यते, कालः एकश्चेदपि तत्र सम्बन्धः भिद्यते इति अचिरादेव दृष्टमस्ति। अतः तत्तत्संसर्गकबोधे तत्तत्समभिव्याहारज्ञानस्य कारणत्वं वक्तव्यं। तत्तत्समभिव्याहारस्य यत् कारणत्वं तत् पृथगेव कल्पनीयमस्ति इति कृत्वा कार्यकारणभावानन्त्यं परिहर्तुं न शक्यते, दुष्परिहरमेव इत्येवं स्थितिः अस्ति इति। एकविशेष्यलाभेऽपि एकविशेष्यत्वलाभेऽपि इत्यस्ति, एकविशेष्यलाभेऽपि भावनारूपस्य एकस्य विशेष्यस्य सर्वत्र लाभेऽपि। यद्यपि भावनारूपः विशेष्यः एकः सर्वत्र अस्ति, तथापि सम्बन्धभेदः अस्ति इति उक्त्वा सम्बन्धभेदेनेति प्रकृते कालिकवृत्तित्व सवृत्त्युत्पत्तिकनाशीयत्वादिसम्बन्धभेदेन इत्यर्थः। कालिकवृत्तित्वं पचति इत्यादिषु कालस्य कालिकवृत्तित्वसम्बन्धः, नश्यति इत्यादौ स्ववृत्त्युत्पत्तिकनाशीयत्वादिसम्बन्धः इत्येवं भिद्यते। आदिशब्देन वर्तमानकालिक स्ववृत्त्यभावप्रतियोगित्वम् इत्येवं नैघटितस्थले। एवं कर्मकरणादिकारकाणां भावनान्वये तत्तत्सम्बन्धभेदेन तदानन्त्यं बोध्यम्। अत्रापि कर्मत्वकरणत्वादीनां निरूपकतासम्बन्धेन कर्मत्वस्य साक्षात् निरूपकतासम्बन्धेन अन्वयः, करणत्वस्य स्वनिरूपित उद्देशकत्वसम्बन्धेन अन्वयः। इत्येवं भावनायां कारकाणाम् अन्वयेपि सम्बन्धः भिद्यते। अतः सम्बन्धभेदः अस्ति, तर्हि तत्र पुनः कार्यकारणभावः अपि भिद्यते इत्येवम् अभिप्रायः। कार्यकारणभावानन्त्येति कार्यकारणभाव अनन्त्येति शाब्दबोधस्य समभिव्याहारज्ञानस्य च यः कार्यकारणभावः तदानन्त्येत्यर्थः। शाब्दबोधं प्रति समभिव्याहारज्ञानं कारणं तद् भिद्यते इति कृत्वा कार्यकारणभावानमपि अनन्त्यं स्यादित्येवं तादृशकार्यकारणभावस्य अनन्त्यं स्यादित्युच्यते। अयमर्थः कालिकवृत्तित्वसंसर्गेण जायमान आख्यातार्थवर्तमानकालप्रकारकबोधं प्रति धात्वाख्यातविशेषसमभिव्याहारज्ञानं कारणम्। कथं कार्यकारणभावः समभिव्याहारज्ञानस्य शाब्दबोधस्य च कार्यकारणभावः कथं भिद्यते इति निरूप्यते। कालिकवृत्तित्वसंसर्गेण जायमान आख्यातार्थवर्तमानकालप्रकारकबोधं प्रति वर्तमानकालनिष्ठ
कालिकवृत्तित्वसंसर्गावच्छिन्नप्रकारतानिरूपितविशेष्यतासम्बन्धेन शाब्दबुद्धित्वावच्छिन्नं प्रति धात्वाख्यातविशेषसमभिव्याहारज्ञानं नै अघटित धात्वाख्यातविशेष नै अघटित नश्यत्याद्यघटित आख्यातविशेषसमभिव्याहारज्ञानं कारणम् इत्येवं वक्तव्यं भवति। यतोहि नै घटितस्थले सम्बन्धः भिद्यते। धातुः अन्य नश्यति धातुः अस्ति चेदपि सम्बन्धः भिद्यते। अतः तथा विशेषपदेन एतद्विवक्षितं नै अघटितत्वम् एवञ्च नश्यति धातु अघटितत्वम् इत्येवम् इति एकः कार्यकरणभावः। अपरः स्ववृत्त्युत्पत्तिकनाशीयत्वसम्बन्धेन जायमान वर्तमानकालप्रकारकबोधं प्रति नशधात्वाख्यातसमभिव्याहारज्ञानं कारणम्। इदानीं स्ववृत्त्युत्पत्तिकनाशीयत्वसम्बन्धेन इत्येवम् एतादृशसम्बन्धेन जायमानवर्तमानकालप्रकारकबोधं प्रति नाम वर्तमानकालनिष्ठ स्ववृत्त्युत्पत्तिकनाशीयत्वसम्बन्धावच्छिन्नप्रकारतानिरूपितविशेष्यतासम्बन्धेन शाब्दबुद्धित्वावच्छिन्नं प्रति नै अघटित नशधातु युक्त आख्यातसमभिव्याहारज्ञानं कारणम् इत्येवं परः कार्यकरणभावो भवति। नै स्थले पुनः अन्यः नै घटित नशधातु अघटित धात्वाख्यातविशेषसमभिव्याहारज्ञानमस्ति चेत् स्ववृत्ति अभावप्रतियोगित्वसंसर्गावच्छिन्न वर्तमानकालनिष्ठप्रकारतानिरूपितविशेष्यतासम्बन्धेन शाब्दबोधो भवति इति तृतीयः कार्यकारणभावो भवति। एवञ्च अत्र स्ववृत्त्युत्पत्तिकनाशीयत्वसम्बन्धः इति तत्रापि नै यदि वर्तते घटः न नश्यति इति यदि उच्यते तर्हि पुनः अन्यादृशः कार्यकारणभावः वक्तव्यः भवति। अन्यादृशो नाम एवं रीत्या नै घटित नशधातु घटित अथवा एवं वक्तव्यं वर्तमानकालनिष्ठ पुनः एतत् स्ववृत्ति उत्पत्तिकनाशी नाम उत्पत्तिक तादृश अभावघटिततया कश्चन सम्बन्धः वक्तव्यः। न नश्यति इति यदि उच्यते तर्हि वर्तमानकाले यस्य उत्पत्तिर्नास्ति तादृश स्ववृत्ति विद्यमानः यः नाशाभावः स्ववृत्ति नाशाभावप्रतियोगिनाशीयत्वादिसम्बन्धावच्छिन्न वर्तमानकालनिष्ठप्रकारतानिरूपितविशेषतासम्बन्धेन शाब्दबुद्धित्वावच्छिन्नं प्रति नै घटित नशधातु घटित आख्यातसमभिव्याहारज्ञानं कारणम् इत्येवं पुनः चतुर्थः कश्चन कार्यकारणभावः भवति। एवं कार्यकारणभाव आनन्त्यमस्ति। एवं स्वाश्रयसमवेतत्वसम्बन्धेन जायमान संख्याप्रकारकबोधं प्रति कर्त्राख्यातसमभिव्याहारः कारणमित्यादिरीत्या तदानन्त्यम्। तत्र पुनः संख्या भावनायामन्वेति इत्यत्रापि अपरः कार्यकारणभावः। यतोहि सः स्वाश्रयसमवेतत्वसम्बन्धेन अन्वेति सामानाधिकरणसम्बन्धेन अन्वेति। अतः संख्यानिष्ठ स्वाश्रयसमवेतत्वसम्बन्धावच्छिन्न प्रकारतानिरूपितविशेष्यतासम्बन्धेन शाब्दबुद्धित्वावच्छिन्नं प्रति कर्त्राख्यातसमभिव्याहारः कारणं तत्रापि विशेषतः स्वाश्रयसमवेतत्वम् उक्तमस्ति इति कृत्वा एतद् आश्रयानेकत्वग्राहकप्रमाणाभावः प्रमाणभावयुक्तकर्त्राख्यातमिति। यतोहि यजेतस्वर्गकामः इत्यादौ पुनः स्वाश्रयसमवेतत्वमिति न भवति। अतः तत्र पुनः अन्यथा अस्ति इति कृत्वा एवं रीत्या तत्र अनेके कार्यकारणभावाः भवन्ति आनन्त्यमस्त्येव इति। सम्बन्धसामान्यसंसर्गकः एव शाब्दबोधो जायते न तु तद्विशेषसंसर्गकः। अनन्तरं सम्बन्धस्य विशिष्य जिज्ञासायां प्रमाणान्तरेण तद्विशेषतात्पर्ये अवधृते तत्तत्सम्बन्धे शाब्दबोधः पर्यवस्यते। अत्र तद्विशेष्ये इति स्यात् कदाचित् तत्तत्सम्बन्धे शाब्दबोधः पर्यवस्यति इति सार्वजनीनमेतते। तत्र किमुच्यते इदानीं सिद्धान्तः उच्यते वस्तुतः सम्बन्धभेदेपि इत्यादि तदर्थम् अवतरणिका दीयते। सम्बन्धसामान्यसंसर्गकः एव शाब्दबोधो भवति। शाब्दबोधे सम्बन्धविशेषः नैव अवधार्यते।
सम्बन्धसामान्यमादाय संसर्गः पर्यवस्यते शाब्दबोधः पर्यवस्यते। अनन्तरं तद्विशेषसंसर्गः प्रथमतः नैव अवगम्यते इति, न तु तद्विशेषसंसर्गकः शाब्दबोधः। अनन्तरं सम्बन्धस्य विशिष्य जिज्ञासायां तदुत्तरकाले सम्बन्धः कः इति विशेषतः उत्तरकाले ज्ञास्यते। प्रमाणान्तरेण तद्विशेषे तात्पर्ये अवधृते, प्रमाणान्तरेण अन्येन केनचित् प्रमाणेन वक्तुः इत्यादिकम् अवधार्य तात्पर्यम् अवधृतं चेत् तत्तत्सम्बन्धे शाब्दबोधः पर्यवस्यते। अत्र पूर्वम् अनयोर्मध्ये अयं संसर्गः तात्पर्यविषयीभूतः आसीत् इत्येवम् अवगम्यते इति, अतः शाब्दबोधस्तत्र पर्यवस्यते इति सार्वजनीनमेतत्। तथा च चैत्रः पचति घटः नश्यति इत्यादौ वर्तमानकालवती पाकादिभावना इति शाब्दबोधे जाते कालिकवृत्तित्वादिसम्बन्धविशेषः विशिष्य न संसर्गतया भासते, अपि तु सम्बन्धत्वेन। तत्र चैत्रः पचति इति वा भवतु, घटः नश्यति इति वा वाक्यं भवतु, तत्र एतावती एव बुद्धिर्भवति। किमिति वर्तमानकालवती पाकादिभावना इत्येव बुद्धिर्भवति। वर्तमानकालवत्त्वं केन सम्बन्धेन इति तु स्पष्टतया नावगम्यते। अतः वर्तमानकालवती पाकादिभावना इति शाब्दबोधे जाते कालिकवृत्तित्वादिसम्बन्धविशेषः विशिष्य नैव संसर्गतया भासते। तादृशशाब्दबोधे कालिकवृत्तित्वादिसम्बन्धविशेषः नैव अवगम्यते इति, अपि तु सम्बन्धत्वेनैव अवगमः। अनन्तरं विशिष्य कालिकवृत्तित्वादिसम्बन्धविशेषावधारणे सति बोधस्तत्र पर्यवस्यते। प्रमाणान्तरेण सम्बन्धविशेषः ज्ञातश्चेत् शाब्दबोधः विशिष्य अवधारिते सम्बन्धे पर्यवस्यति इत्येवम्। एवञ्च सम्बन्धसामान्यसंसर्गक कालप्रकारक भावनाविशेष्यकबोधं प्रति तादृशतिङ् समभिव्याहारज्ञानं कारणम् इत्येकः एव कार्यकारणभावः इति न तदानन्त्यतादवस्थितम् इत्याशयेन समाधत्ते वस्तुतः सम्बन्धभेदेऽपि इति। तर्हि इदानीं यस्मात् प्राथमिकबोधवेलायां सम्बन्धविशेषः नैव अवधार्यते, अतः सम्बन्धसामान्यसंसर्गक कालप्रकारकभावनाविशेषकबोधं प्रति तादृशतिङ् समभिव्याहारज्ञानं कारणमित्येकः एव कार्यकारणभावः पर्यवस्यति इति कृत्वा तत्र अनन्त्यादिदोषो नास्ति इत्येव अभिप्रायः। न हि केवलं कालान्वये एव अयं प्रकारः, किन्तु पदार्थान्वयमात्रे इत्याह सम्बन्धसामान्येन तद्विशेषकमिति तत्प्रकारकमित्यनेनैव तत्र द्योत्यते। पदार्थसामान्यमादाय अयं कार्यकारणभावः अस्ति, न तु कालमादाय इत्येवम्। आख्यातार्थसङ्ख्याद्यन्वयेऽपि एकः एव कार्यकारणभावः इति महल्लाघवम् इति भावः। सम्बन्धसामान्येन तत्प्रकारकमित्यनेन सङ्ख्याप्रकारकमित्यपि स्वीकर्तुं शक्यते। अतः एकः एव कार्यकारणभावः पर्यवस्यते। सम्बन्धविशेषसंसर्गबोधस्तु पाश्चात्यः मानसः एव इति बोध्यम्। पश्चाज्जायमानमानसबोधे सः विषयः भवति सम्बन्धविशेषः, यतोहि तात्पर्यावधारणं मध्ये अपेक्षते इति कृत्वा। अतः तदादाय अत्र दोषारोपः कर्तुं न शक्यते। तस्य कार्यकारणभावस्य तस्य उपपत्तौ कारणत इत्येवम् एकस्यैव तस्य उपपत्तौ, तस्य नाम कार्यकारणभावस्य सम्बन्ध अननुगमस्य अदोषत्वात् इत्येवमस्ति। सम्बन्ध अननुगमस्य तदनेकत्वस्य सम्बन्धविशेषाणाम् अनैक्यरूपस्य तदनेकत्वस्य सम्बन्ध अनेकत्वस्य सम्बन्धविशेषाणाम् अनैक्यरूपस्य इत्येवम्। सम्बन्ध अननुगमो नाम सम्बन्धस्य अनुगमो नास्ति, केनचित् रूपेण ऐक्यसम्पादनं न भवति। अनेकत्वमस्ति, अतः सम्बन्धविशेषाः ये वर्तन्ते तेषाम् अनैक्यरूपत्वम् अस्ति इति कृत्वा अदोषत्वादिति। तथा च न भवदापादितकार्यकारणभाव आनन्त्यदोषप्रसक्तिरिति भावते। यदा यदापादनं कृतं तदत्र नास्ति, कार्यकारणभावाद्यानन्त्यप्रसक्तिरत्र नास्ति इत्येवम्। सम्बन्ध अनुगमो नास्ति इति चेदपि नास्ति, सम्बन्धसामान्येन अस्माभिः कार्यकारणभावः कल्प्यते। तत्रार्थे सम्प्रतिपन्नदृष्टान्तमाह यथैवेति। घटवद्द्रव्यमित्यादि विचारः। घटवद्द्रव्यम् इति वाक्यात् सम्बन्धसामान्यसंसर्गकः घटप्रकारकः मतुबर्थद्रव्यविशेष्यकः बोधो जायते।
न तु संयोगसमवायादिविशेषसम्बन्धसंसर्गकः तद्वत् प्रकृतेऽपि इति भावः। घटवद्द्रव्यमित्यादि वाक्यात् कथं तत्र बोधो भवति इति निरूप्यते। सम्बन्धसामान्यसंसर्गकः घटप्रकारकः मतुबर्थद्रव्यविशेष्यकः बोधो जायते। विशेषतः तत्र पुनः सम्बन्धविशेषस्तु न अवधार्यते तदेव अत्र न तु संयोगसमवायादिविशेषसम्बन्धसंसर्गकः तत्र तेषां विशेषतः अवधारणं न भवति यथा तद् प्रकृतेऽपि कालस्य कृत्यन्वयेऽपि तथा इति भावः। संयोगेति द्रव्यपदेन भूतलादीनां ग्रहणे संयोगः संयोगसमवायकालिकादिसम्बन्धः इत्यस्ति पङ्क्तिः। तत्र संयोगः कदा भवति इत्येवं निरूप्यते। द्रव्यम् इति पदेन घटवद्द्रव्यम् इत्यत्र द्रव्यमिति पदेन भूतलादीनां यदि ग्रहणं क्रियते तर्हि तत्र संयोगसम्बन्धः। अवयवः यदि गृह्यते कपालाद्यवयवग्रहणे समवायसम्बन्धः कालग्रहणे कालिकसम्बन्धः इत्येवं चैत्रादीनां ग्रहणे स्वस्वामिभावस्सम्बन्धः आदिशब्दः अस्ति संयोगसमवायकालिकादिसम्बन्धः आदिशब्देन स्वस्वामिभावसम्बन्धः। तत्र वत् इति मतुप्रत्ययः षष्ठ्यर्थेऽपि भवति अतः सप्तम्यर्थेऽपि भवति अतः स्वस्वामिभावसम्बन्धोऽपि विवक्षितः इति वक्तुं शक्यते। एवंविधसम्बन्धभेदेऽपि इत्यर्थः। घटवत् इति इत्यस्य कथं तत्र विग्रहः अस्ति इति चेत् घटः अस्यास्तीति घटवत् घटः अस्मिन् अस्तीति घटवत् अतः षष्ठ्यर्थे सप्तम्यर्थे च मतुप् तद् अस्य अस्मिन् अस्तीति मतुप् अस्य अस्मिन् इत्युभयथापि वर्तते इति कृत्वा घटः चैत्रस्य अस्तीति कृत्वा घटवान् चैत्रः इति वक्तुं शक्यते। अतः स्वस्वामिभावसम्बन्धोऽपि तत्र स्वीकर्तुं शक्यते। सम्बन्धसामान्येति न तु संयोगादिसम्बन्धविशेषसंसर्गकः बोधः इत्याशयः। संयोगादिसम्बन्धविशेषाणां बोधः न भवति सम्बन्धसामान्यमेव बुध्यते। एवञ्च सम्बन्धः सम्बन्धत्वेन संसर्गमर्यादया भासते न तु विशिष्य संयोगत्वसमवायत्वादिना इति भावः। स्पष्टः एव अस्ति। मत्वर्थद्रव्यविशेष्यके इति अयमर्थः मतुपः प्रकृत्यर्थविशिष्टवाचत्वमेव सम्बन्धस्य वाक्यार्थविधया विशेषणविशेष्यभावबोधोत्तरम् अर्थाद्वा प्रतीत्युपपत्तेः। मतुप् द्रव्यं बोधयति इति किमर्थं सम्बन्धे भवतु सम्बन्धिनि वा भवतु इति चेत् तत्र उच्यते प्रकृत्यर्थविशिष्टवाचि एव मतुप्। सम्बन्धः तत्र वाक्यार्थविधयैव अवगम्यते। विशेषणविशेष्यभावबोधोत्तरम् अर्थात् विशेषणविशेष्यभावबोधोत्तरं वाक्यार्थविधना भासते अथवा अर्थाद्वा प्रतीयते इत्येवं द्वेधा सम्बन्धः वाक्यार्थविधया वा बुध्यते अर्थाद्वा प्रतीयते वदा विशेषणविशेष्यभावोत्तरकाले अर्थात् प्रतीयते इत्येवम्। अत्र प्रमाणं प्रदर्श्यते उक्तञ्च वार्तिककृता सर्वत्र यौगिकैः शब्दैर्द्रव्यमेवाभिधीयते न हि सम्बन्धवाचित्वं सम्भवत्यति गौरवात् इति। यौगिकशब्दः यो यः यौगिकशब्दः सः सर्वोऽपि द्रव्यमेव अभिधत्ते। सम्बन्धवाचित्वं कस्यापि यौगिकशब्दस्य नास्ति अतिगौरवं स्यात्। सम्बन्धोऽपि वक्तव्यः सम्बन्धी अपि बोधनीयः इति गौरवं तदपेक्षया द्रव्यस्यैव बोधः सम्बन्धस्तु वाक्यार्थविधया वा अर्थापत्या वा बुध्यते इत्येवं भवतु इति। न च अनन्तद्रव्येषु शक्तिग्रह असम्भवः। द्रव्यम् अनन्तानि द्रव्याणि वर्तन्ते अनन्तेषु द्रव्येषु कथं शक्तिग्रहः वक्तुं शक्यते इति चेत् एकमुपलक्षणीकृत्य तत्सम्भवात् उपलक्षणं किञ्चिदेकं स्वीकृत्य शक्तिग्रहः उपपादयितुं शक्यते। न च उपलक्षणीभूता घटदण्डादयः अपि नाना वर्तन्ते। घटवत् वत् मतुप्रत्ययस्थले विचारः क्रियते तर्हि कश्चन प्रकारः घटवत् दण्डवत् दण्डीपुरुषः इत्यत्र दण्डः घटवत् इत्यत्र घटः इत्येवं भिद्यते किल उपलक्षणीभूतः घटः दण्डः इत्येवं धर्माः भिद्यन्ते तेऽपि नाना वर्तन्ते। अतः तत्र उपलक्षणम् एकमिति कथं वक्तुं शक्यते इति चेत् तद्वृत्तिजात्य अनुगमस्तु वक्तुं शक्यते। तद्वृत्तिजातिरपि भिन्ना न च तदपि घटत्वदण्डत्वरूपम् अनेकविधम्
इति चेत् प्रकृत्यर्थत्वेन अनुगमः वक्तुं शक्यते इत्येवं। नाम मतुप्रत्ययस्य या प्रकृतिः अस्ति घटवत् इत्यत्र घटः, दण्डवत् इत्यत्र दण्डः, दण्डी इति वा दण्डः। तादृशप्रकृत्यर्थत्वेन अनुगताः ये प्रकृत्यर्थाः तदुपलक्षितद्रव्यविशिष्टा इत्येवं रूपेण अत्र शक्तिग्रहः वक्तुं शक्यते इत्येवम् अर्थः। अतः मतुपादनः द्रव्यमेव अभिदधति न सम्बन्धं नापि सम्बन्धिनं। सम्बन्धः अपि तेन न बुध्यते, सम्बन्धी अपि न बुध्यते मतुप्रत्ययेन। अतः घटवदित्यतः मतुबर्थद्रव्यविशेष्यकः बोधः इति। निर्विशेषं न सामान्यमिति न्यायेनाह तत्त्वेन जिज्ञासायाम् उत्तरकाले विशेषतः जिज्ञासा भवति। सामान्यम् अवधारितं चेत् उत्तरकाले विशेषतः जिज्ञासा भवति। अतः तत्र उच्यते निर्विशेषं न सामान्यमिति न्यायेन। तत्त्वेन नाम विशेषरूपेण इत्यर्थः। प्रमाणान्तरेण तात्पर्ये अवधारिते इत्येवमस्ति। प्रमाणान्तरेण नाम प्रत्यक्षादिना, तात्पर्ये सम्बन्धविशेषे वक्तुस्तात्पर्ये अवधारिते। यत्र एकस्मिन्नेव संसर्गे तात्पर्यम् अवधारितम् इत्येवमस्ति, तत्र संयोगे कालिके वा एकस्मिन्नेव। एवं तद्वाक्यात् सामान्यसंसर्गकबोधम् उपवर्ण्य प्रकृतार्थ उपयोगितां दर्शयति तत्र च। तत्र च वस्तुतः तात्पर्यविषयीभूतस्यापि सम्बन्धस्य इत्येवमस्ति तद्। तद्वाक्यं नाम घटवद्द्रव्यमित्यस्मिन् स्थले विशेषतः विचारः कृतः। प्रकृते कथम् उपयोगः अस्ति अस्य विचारस्य इत्येवं दर्शनार्थं तत्र च घटवद्द्रव्यमित्येतद्वाक्यार्थविषये तत्त्वेन बोधस्य सम्बन्धस्य विशेषरूपेण अवगाहिनः बोधस्य। तत्त्वेन बोधो नाम विशेषरूपेण सम्बन्धः यस्मिन् बोधे अवगम्यते तादृशबोधस्य प्रमाणान्तर अधीनतया प्रत्यक्षादिप्रमाणान्तर अधीनतया इत्येवं। प्रमाणान्तरं प्रत्यक्षादिप्रमाणान्तरं सम्बन्धत्वेनैवेति एवेन संयोगत्वादिना संयोगादिर्व्यावृत्तिः। सम्बन्धत्वेनैव सम्बन्धः इत्येवम् अत्र अस्ति। सम्बन्धत्वेनैव बोधः इत्यस्ति। एव शब्देन संयोगत्वेन संयोगः वार्यते। एवेन नाम एव शब्देन संयोगत्वादिना संयोगादिर्व्यावृत्तिः। कार्यकारणभावानन्त्यम् इति। घटवद्द्रव्यम् इत्येवंविधसमभिव्याहारज्ञानस्य तद्वाक्यजन्यशाब्दबोधस्य च यः कार्यकारणभावः तदानन्त्यं न इत्यर्थः। न इति पूर्वमस्ति, कार्यकारणभावानन्त्यं न इति मूले अस्ति। तद् कीदृशकार्यकारणभावः इत्युच्यते घटवद्द्रव्यमित्येवं विधसमभिव्याहारज्ञानस्य समभिव्याहारज्ञानस्य शाब्दबोधस्य च यः कार्यकारणभावः तदानन्त्यं नास्ति। तद्वत् कालप्रकारकभावनाविशेषकबोधस्यापि सम्बन्धसामान्यसंसर्गकत्वात् न कार्यकारणभावानन्त्यम् इति प्रकृतप्रघट्टकार्थः इति बोध्यम्। दृष्टान्ते तद् योजितमस्ति। दृष्टान्ते यदस्ति तद् दार्ष्टान्तिके योजितम्। पुनः अत्र बाधप्रतिबद्धप्रतिबन्धकभावादिविचारः। ननु घटवद्द्रव्यमिति वाक्यात् सम्बन्धसामान्यसंसर्गकबोधस्वीकारे संयोगेन न घटवद्द्रव्यम् इत्यादि वाक्यजन्यज्ञानानां प्रतिबद्धप्रतिबन्धकभाव अनिर्वाहः इत्यत आह। घटवद्द्रव्यम् इति वाक्यात् सम्बन्धसामान्यमेव बुध्यते इति यदि स्वीक्रियते, सम्बन्धविशेषस्य बोधो नास्ति इत्याद्युच्यते, तर्हि संयोगेन न घटवत् द्रव्यं द्रव्यं संयोगेन न घटवत् इति किञ्चित् बाधज्ञानमस्ति। पुनः घटवद्द्रव्यम् इत्यपि वाक्यमस्ति। अनयोर्मध्ये प्रतिबद्धप्रतिबन्धकभावः वक्तुं न शक्यते किल इत्येवं। यतोहि भवता संसर्गविशेषः भवता नैव अवधार्यते इत्युच्यते। घटवद्द्रव्यमित्यादौ सम्बन्धविशेषः नैव अवगम्यते, तर्हि प्रतिबद्धप्रतिबन्धकभावः न स्यादनयोर्मध्ये इति। अतः पर्यवसितबोधमादाय इत्येवमस्ति। पाश्चात्यमानसबोधमादायैव तन्निर्वाहः। यः प्रतिबद्धप्रतिबन्धकभावः
सः मानसबोधमादाय एव वक्तव्यं। मानसबोधे तु सम्बन्धविशेषः अवधार्यते। अतः तदनुसारेण प्रतिबद्धप्रतिबन्धकभावः मानसबोधमादाय वक्तव्यः इत्येवम्। ननु घटवद्द्रव्यमिति वाक्यात् शाब्दबोधः एव सम्बन्धविशेषसंसर्गकः स्वीक्रियताम्। किं संयोगादिसम्बन्धस्य मानसत्वस्वीकारेण इत्यतः अत एवेति। अत एव संयोगेन न घटवद्द्रव्यमित्यादि। सम्बन्धविशेषसंसर्गकः एव भवतु, सम्बन्धविशेषः मानसबोधे बुध्यते इत्यादि मास्तु इति। जायमान घटवद्द्रव्यमिति वाक्यात् जायमान सम्बन्धान्तरं समवायादिसम्बन्धान्तरम् आदाय पर्यवस्यति। शाब्दबोधस्यैव सम्बन्धविशेषसंसर्गकत्वे संयोगेन न घटवत् इति बोधसत्तायां घटवदिति ज्ञानोत्पत्तेः असम्भवात् तदुत्पत्तिः अनुभूयमाना न सङ्गच्छेत इति भावः। समीचीनतया उक्तम्। यदि आदौ एव सम्बन्धविशेषः अवगम्यते तर्हि संयोगेन न घटवति इति बाधबुद्धिर् यस्मिन् काले अस्ति तस्मिन् काले केनचित् घटवद्द्रव्यम् इत्येवम् उक्तमस्ति। तत्र घटवद्द्रव्यमित्यनेन तु बोधः जायते, परन्तु संयोगसम्बन्ध यदि संयोगः विशेषतः अवधारितश्चेत् तत्र नाम बाधबुद्धिरस्ति इति कृत्वा शाब्दबोधः एव न स्यात्, परन्तु बोधस्तु जायते। अतः तत्र सम्बन्धविशेषः पूर्वं नैव अवधारितः इति वक्तुं शक्यते। अतः एव तथा अवतरणिका दत्ता। घटवद्द्रव्यमिति वाक्यात् शाब्दबोधः एव सम्बन्धविशेषसंसर्गकः भवतु, मानसबोधे सः विषयः इत्यादि किमर्थम् इति चेत् एतदर्थं। मानसबोधे सः विषयः इति न स्वीक्रियते। प्राथमिकबोधवेलायामेव सम्बन्धविशेषः अवधार्यते इति उच्यते। तर्हि संयोगेन न घटवत् द्रव्यम् इति बाधबुद्धिसमकाले घटवद्द्रव्यमिति वाक्यात् शाब्दबोधः न स्यात्, परन्तु शाब्दबोधः जायते, सम्बन्धान्तरम् आदाय शाब्दबोधो भवितुमर्हति इत्येव। अतः सम्बन्धान्तरं समायादिसम्बन्धान्तरम् आदाय पर्यवस्यति इति। शाब्दबोधस्यैव सम्बन्धविशेषसंसर्गकत्वे संयोगेन न घटवत् इति बोधसत्तानां घटवत् इति ज्ञानोत्पत्तेः असम्भवात् तदुत्पत्तिः अनुभूयमाना न सङ्गच्छेत। अतः सम्बन्धविशेषः पूर्वं नावगम्यते इत्येवमुच्यते। ननु तर्हि संयोगेन न घटवत् इति बुद्ध्या किं विषयबुद्धिर्बाध्यते इत्यत आह। अस्य प्रतिबद्धप्रतिबन्धकभावः नास्ति वा अस्मिन् स्थले। संयोगेन न घटवत् इति घटवद्द्रव्यं संयोगेन द्रव्यं न घटवत् घटवद्द्रव्यं द्रव्यं घटवत्, अनयोः प्रतिबद्धप्रतिबन्धकभावः एव नास्ति वा इति चेदस्ति, अंशे अस्ति, तदत्र उच्यते। संयोगेन न घटवत् इति बुद्ध्या किं विषयबुद्धिर्बाध्यते इत्यतः संयोगविषयता इति। अस्याः तद्वाक्यजायाः बुद्धेः, तद्वाक्यजाया नाम तद्वाक्यजन्यायाः बुद्धेः इत्येवम्। संयोगविषयकत्वं बाध्यते तावदेव, सर्वांशबुद्धिः न प्रतिबध्यते, तस्याः बुद्धेः संयोगविषयकत्वमेव प्रतिबध्यते इत्यर्थः। आपाततः प्रतीता संयोगविषयता तु तस्याः बुद्धेः आपाततः प्रतीता इत्येवमस्ति। तत्र आपाततः इत्युच्यते। आपाततः इति शब्दस्य अर्थः विमर्शेन मिथ्याज्ञाननाशः पातशब्दार्थः। पातः इत्यस्य कः अर्थः? विमर्शेन मिथ्याज्ञानस्य नाशः। विचारं कृत्वा मिथ्याज्ञानस्य नाशः यः अस्ति सः पातशब्दस्य अर्थः। तं मर्यादीकृत्य इति आपातम् अव्ययीभावः। आपातमिति समासः अस्ति, अव्ययीभावसमासः अस्ति। कथं विग्रहः इति चेत् तं मर्यादीकृत्य, पातं मर्यादीकृत्य इत्यापातं नाशपर्यन्तम् इत्यर्थः।
विमर्शेन मिथ्याज्ञाननाशपर्यन्तम् इत्यर्थः। आपातं नाम विमर्शेन मिथ्याज्ञाननाशपर्यन्तं। ततः सप्तम्यन्तात् सार्वविभक्तिकस्तसिः अज्ञानकाले इत्येवं। नाम नाशपर्यन्तं नाशपर्यन्तं नाम तादृशनाशकाले इत्येवं। मिथ्याज्ञाननाशपूर्वभावि कालः नाम अज्ञानकालः इत्येवम्। अतः सप्तम्यन्तात् नाम सप्तमी अर्थाभिप्रायेण सार्वविभक्तिकस्तसिः अस्ति। अतः अज्ञानकाले आपाततः प्रतीता नाम अज्ञानकाले प्रतीता इत्येवमर्थः। घटवद्द्रव्यमिति वाक्यजन्यबुद्धेः आपाततः अज्ञानकाले संयोगविषयता प्रतीता अस्ति सामान्यतः। विशेषतः अज्ञानकाले नाम तात्पर्यज्ञानं नास्ति इदमेव ज्ञं तात्पर्यज्ञानं नास्ति इत्यज्ञानम्। अज्ञानकाले नाम तात्पर्यज्ञानाभावकाले इत्यर्थः। घटवद्द्रव्यमिति वाक्यजन्यबुद्धेः तात्पर्यज्ञान अभावकाले संयोगविषयता प्रतीता सैव संयोगेन न घटवत् इति वाक्यजन्यबुद्ध्या बाध्यते इति भावः। सैव नाम संयोगविषयता एका एव बाध्यते, अन्यस्य कस्यापि तत्र बाधो नास्ति इति। प्रकृतार्थ उपष्टम्भकतया दृष्टान्तान्तरमाह घटो नास्ति इत्यादिषु स्थलेषु इति। अत्रापि सम्बन्धसामान्यावच्छिन्नप्रतियोगितासम्बन्धः एव शाब्दबोधविषयः। सम्बन्धसामान्यं तत्र संयोगत्वेन संयोगः इत्यादि न। पश्चात् सा प्रतियोगिता किं सम्बन्धावच्छिन्ना इति विशेषजिज्ञासायां प्रमाणान्तरेण तात्पर्यनिर्णयानन्तरं संयोगादिविशेषसम्बन्धावच्छिन्नत्वं मानसमेव इति भावः। तत्रापि आरम्भकाले सम्बन्धसामान्यवच्छिन्नप्रतियोगिताक अभावः इत्येवम्। यतोहि सम्बन्धविशेषस्तु तत्र न अवधारितः। सम्बन्धसामान्यमित्यादीनां प्रतियोगितायां कश्चन सम्बन्धः इत्येवम्। कः इति न ज्ञायते। तथा तदुत्तरकाले विशेषतः विचारः क्रियते कस्य सम्बन्धः स्यादित्येवं रीत्या तात्पर्यम् अवधार्य तदुत्तरकाले तर्हि संयोगसम्बन्धावच्छिन्नप्रतियोगिताक घटाभावः विषयः इत्येवम् अवधार्यते। इदमवधारणं मानसम् इत्येवम्। प्रकरणार्थमुपसंहरति अत इति। अतः सम्बन्धभेदेपि न कार्यकारणभावभेदः इत्यस्ति। सम्बन्धभेदेपि कालस्य भावनान्वये कालिकवृत्तित्वादिसम्बन्धभेदेपि कालिकवृत्तित्वं स्ववृत्त्युत्पत्तिकनाशीयत्वम् इति भेदेपि कार्यकारणभावभेदो नास्ति। सम्बन्धभेदेपि कार्यकारणभावभेदाभावे दृष्टान्तान्तरमाह एवमिति। सम्बन्धभेदवत् यथा सम्बन्धभेदः अस्ति चेदपि कार्यकारणभावानन्त्यं नास्ति, तद्वत् प्रकारविशेषभावभेदः अस्ति चेदपि क्वचित् कार्यकारणभावः कार्यकारणभावान्तरं न स्वीकृतम् इत्येवं वक्तुम् एवम् इत्युक्तम्। तदनुगमकधर्मैक्ये इत्यस्ति। प्रकारविशेषयोः अनुगमकः यः धर्मः सः नामार्थत्वरूपः तस्य एकत्वादेव अत्र कार्यकारणभावभेदो नास्ति। नामार्थानाम् अभेदेनान्वयः इत्येवम्। श्वेतरक्ते इति श्वेतो घटः रक्तो घटः इत्यत्र प्रकारः भिन्नः। घटपटेति विशेष्यभेदः। श्वेतो घटः श्वेतः पटः इत्यादौ प्रकारः एकः विशेषः भिन्नः इति। तस्मिन् स्थलेपि व्युत्पत्तिभेदः नास्ति, एका एव व्युत्पत्तिरस्ति इत्येवं रूपेण सम्बन्धभेदः मानसबोधे विषयः भवति। सम्बन्धभेदो नाम सम्बन्धविशेष अवधारणं मानसमेव। प्राथमिकशाब्दबोधे तु सम्बन्धसामान्यमेव अवधार्यते। अतः एकः एव कार्यकारणभावः समभिव्याहारज्ञानस्य शाब्दबोधस्य च एकः एव कार्यकारणभावो भवति इति कृत्वा तत्र अनुपपत्तिः न काचन वर्तते, गौरवं नास्ति इत्येवं निरूपणं कृतं। तदुत्तरकाले कार्यकारणभावभेदः अङ्गीक्रियते चेदपि भावनायाः मुख्यविशेषत्वं व्यवस्थापयितुं शक्यते इत्यादि निरूपणमस्ति। तत् अग्रिमकक्षायां भवतु। नमस्कारः।